मीमांसकमतं तत्र किं भवति इति. आख्यातार्थः भावना, सा प्रवृत्तिरूपा भावना, आर्थी भावना इति उच्यते. लिङर्थः शाब्दी भावना, शाब्दी भावना प्रेरणारूपा, लोके अभिप्रायविशेषरूपः भवति. प्रवर्तयितुः अभिप्रायविशेषरूपा शाब्दी भावना. वेदे तु तत्र विधिवाक्यं वर्तते खलु, शब्दनिष्ठा, लिङ्गादिशब्दनिष्ठः एव व्यापारः इति स्वीक्रियते. अत्र किं भवति अस्माकं सिद्धान्ते, भावप्रधानम् आख्यातम् इति स्मृत्या आख्यातार्थभावनायाः एव सर्वत्रापि मुख्यविशेष्यत्वं शाब्दबोधे. शाब्दभावनायाः अपि तत्रैव अन्वयो भवति. कुत्र? आख्यातार्थभावनायां. केन सम्बन्धेन? पश्यामः. यदा विधिवाक्यं भवति अर्थात् नञ् न भवति, तदानीं शाब्दीभावनायाः आख्यातार्थे प्रयोज्यतासम्बन्धेन अन्वयः. शाब्दीभावना प्रयोज्या आर्थी भावना. इतोपि विवरणं क्रियते. गामानय इत्युक्तं, गामानय इत्यत्र लिङर्थः प्रवर्तना, आख्यातार्थः प्रवृत्तिः. प्रवर्तना प्रयोज्या प्रवृत्तिः इति अर्थो लब्धः अन्वये सति. प्रवृत्तेः, अत्र प्रवृत्तेर्विशेषणं वर्तते, गवानेनानुकूलप्रवृत्तिः इयं. गवानेनानुकूलप्रवृत्तिः इयं प्रवर्तना प्रयोज्या, साक्षात् प्रवर्तनाजन्यान. तत्र प्रयोज्यत्वं नाम किं? प्रवर्तनाज्ञानजन्य इष्टसाधनत्वानुमिति प्रयोज्यत्वं. प्रथमतः प्रवर्तनाज्ञानं जायते वाक्यश्रवणसमनन्तरम्. अयं मां प्रेरयति, गवानयनं कर्तुं प्रेरयति इति प्रेरणाज्ञानं जायते. ततः परम् अहम् अयं चिन्तयति, आम् एवं चेत् तत् मम इष्टसाधनं स्यात्. यदि इष्टसाधनं न स्यात् तर्हि किमर्थम् अयम् आप्तः मां प्रेरयेत्? तस्मात् प्रेरणाज्ञानोत्तरं सः इष्टसाधनत्वम् अनुमिमीते. सम्यक्. तर्हि इष्टसाधनत्व अनुमित्यनन्तरं सः प्रवर्तते. इदानीम् इष्टसाधनत्वम् अनुमानेन लब्धम्. कथं? सर्वत्र अस्माभिः अवगन्तुं शक्यते. यदा आप्तः पुरुषः अस्मान् प्रेरयति, इदानीं पिता पुत्रं प्रेरयति, पठ इति प्रेरयति खलु, पठने प्रवर्तयति. तर्हि किमर्थं पठनेन किं भवति? अवश्यं किञ्चित् भवति, किञ्चित् फलं भवति. यदि किञ्चित् फलं न स्यात् तर्हि अयं मां तत्र न प्रवर्तयेत्. पठनेन कस्य लाभः? यः पठति तस्य लाभः भवति, ज्ञानलाभो भवति. एवञ्च तत्र आप्तः यदा प्रेरयति तदानीं यः प्रवर्तते तस्य लाभो भवति, किञ्चित् इष्टं सिद्ध्यति. एवञ्च यत्र यत्र आप्तप्रवर्तनाविषयत्वं तत्र तत्र इष्टसाधनत्वम् इति एकः व्याप्तिग्रहः वर्तते. वेदः यदा प्रवर्तयति, प्रवर्तनां बोधयति, तदानीम् अवश्यं तत्र मम इष्टसाधनत्वं ज्ञातुं शक्यते. यथा सामान्यतः लोके एव यदा एवं व्याप्तिरस्ति, आप्तः प्रवर्तयति चेत् सः विषयः अवश्यम् इष्टसाधनं भवति. तर्हि परमाप्तः खलु वेदः. तर्हि वेदेन यत्र प्रवर्त्यते तत्र अवश्यम् इष्टसाधनत्वं स्यात्. एवञ्च तत् इष्टसाधनत्वम् अनुमानेनैव ज्ञातुं शक्यते. एवम् अनुमानप्रयोगः क्रियते. यागः मम इष्टसाधनम्, यागः इति पक्षः, इष्टसाधनत्वं साध्यं. हेतुः कः? आप्तनिष्ठप्रवर्तनाविषयप्रवृत्तिविषयत्वात् इति हेतुः. अनेन हेतुना इष्टसाधनत्वम् अवगन्तुं शक्यते. यदा इष्टसाधनत्वम् अवगतं तदा अन्यलभ्यमिति कृत्वा अस्य शब्दार्थत्वं न वक्तव्यम्. अनन्यलभ्यशब्दार्थः इति मीमांसान्यायः. शब्दस्य शक्तिः तस्मिन्नेव अर्थे कल्पनीया यः अर्थः शक्तिकल्पनां विना न लभ्यते. गङ्गाशब्दस्य गङ्गायां घोषः इति वाक्ये तीररूपार्थे प्रयोगो भवति. तर्हि गङ्गाशब्दस्य तीरमिति एकः अर्थः इति वक्तव्यं वा? न वक्तव्यं. यतः तीररूपार्थे शक्तिकल्पनां विनैव लक्षणया अयमर्थो लभ्यते किल. अनन्यलभ्यशब्दार्थः इति न्यायात् गङ्गाशब्दस्य तीरे शक्तिर्न कल्पनीया. तद्वदेव इष्टसाधनत्वमपि अनुमानलभ्यं भवति प्रवर्तनाज्ञानोत्तरम् इति कृत्वा.
ಅನ್ಯಲಭ್ಯತ್ವಾದೇವ ಲಿಂಗಃ ವಾಚ್ಯಾರ್ಥೋ ಭವಿತುಂ ನಾರ್ಹತಿ. ತಸ್ಮಾತ್ ಇಷ್ಟಸಾಧನತ್ವಸ್ಯಾಪಿ ಲಿಂಗರ್ಥತ್ವನ್ನ ವಕ್ತವ್ಯಂ. ಏವಮೇವ ಕೃತಿಸಾಧ್ಯತ್ವಸ್ಯಾಪಿ ಯದಾ ಆಪ್ತಃ ಪುರುಷಃ ಕಸ್ಮಿಂಶ್ಚಿತ್ ವಿಷಯೇ ಪ್ರವರ್ತಯತಿ ತರ್ಹಿ ತೇನೈವ ಇದಂ ಅನುಮಾತುಂ ಶಕ್ಯತೆ ಇದಂ ಮಯಾ ಕರ್ತುಂ ಶಕ್ಯಂ ಇತಿ. ಯತಃ ಅಶಕ್ಯೇರ್ಥೇ ಆಪ್ತಃ ನ ಪ್ರವರ್ತಯತಿ. ಚಂದ್ರಮಂಡಲಮಾಹರ ಇತಿ ವದತಿ ವಾ ನ ವದತಿ.